देवी महात्म्यं सप्तशती अथ द्वितीयोऽध्यायः। ओम मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता पुष्टिच्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थे जपे विनियोगः। ध्यानम् ओम अक्षस्रक्परसं गदेषु कुलिसं पद्मं धनुक्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभजनं शूलं वाससुदर्शने च ददति हस्तै प्रबालप्रभां सेवे शौर्यविवर्धिनी महालक्ष्मीं सरोजस्थिताम्। ओम ह्रीं ऋषिर्वाच देवासुरमबोद्युद्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिके देवानां च पुरन्दरे तत्रास्त्रै महावीर्यै देवसैन्यं पराजितं चित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः। ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गण्डध्वजौ यथा वृत्तं तयोः सद्वन्महिषासुरचेष्टितं तिदशा कथयामासु देवाविभवविस्तरं सूर्येन्द्राण्यग्निलेन्दूनां यमस्य वर्णस्य च अन्येषां चाधिकारां च स्वयमेवाधितिष्ठति। सर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना एतत् कथितं सर्वम् अमरारिविशेषितं शरणं व प्रपन्नास्मो मदस्तस्य विचिन्तितम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः सकारकोपं शम्भुश्च भृकुटिकुटिलाननौ ततो अतिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं समगत्तेजः तच्चैत्यं समगच्छत अतीव तेजसस्फुटं ज्वलन्तीमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं दिशा यजभूच्छाम्भवं तेजः तेना जायत तन्मुखम् याम्येन चाभवं केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्गूरु निकम्भस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जन्ये तथा पावकतेजसा भुवौ च सन्ध्ययोस्तयते जगः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तत समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्य मुदं प्रापुः अमरामंशार्जिताः शूलं शूलाद्विनिष्कृत्य ददौ तस्यैति नाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य सचक्रतः शङ्खं च वर्णशक्तिं ददौ तस्यै उपासनः मार्को दत्तवान् चापं बाणपूर्णे ततेषुधि वज्रमिन्द्र समुत्पाद्य कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टाम् ऐरावताद् गजात् कालदण्डाद्यमो दण्डं पाशुं शाम्भुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलम् समस्तरोमकूपेषु इन्द्रस्मिन् दिवाकरः कालस्य दत्तवान् खड्गं तस्याः चर्म च निर्मलं क्षीरोदश्चामलमहारम् अजरेख तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु
नूपुरौ इमलौ तद्वद् द्रैवे एकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता सङ्गुलीषु च विश्वकर्मा ददौ तस्यै कर्षुं चाति निर्मलम् अस्त्राणि अनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजामालां शिरसि चापराम् अदजलदिस्तस्यै पङ्कजं चाति शोभनम् इमवान् वाहनं सिंहं रत्नानि विधानि च ददा वसून्यं सुरया पानपात्रं धनाधिपः शेषस्य सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै दत्ते पृथ्वीमिमाम् अन्यैरपि स्वेदेवी भूषणैरायुधैः सखा सम्मानिता ननादोक्तैः साटरासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायताति महता प्रतिशब्दो महानभूत् चिक्षुभुत्सकलालोकाः समुद्राश्च सकम्पिरे सकालवसुधातेलुः सकलास्तमसीधराः जयेति देवाः समुदा तामोति सिंहवाहिनी तुष्टुविर्मुनयश्चैनां भक्तिनमात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारेव सन्नद्धा किल सैन्यास्ते समुत्तस्रुदायुधाः आहात्मेतदिति क्रोधात् आभाष्यमनुशास्त्रः अद्य तावत् तं शब्दम् अशैशैरश्रीमृतः तददश ततो देवीं व्याप्तलोकत्रयं दिशा पादाक्रान्त्या न सबुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्जानिस्वनेन ताम् दिशो भुजसहस्रेण समस्ताभ्या प्रशंसिताम् तत प्रवृते युद्धं तया देव्या सुरद्विषाम् तस्त्रास्त्रिबहुधा मुक्तैः आदीपितदिगन्तरम् महिषासुरसेनानी शिक्षुराख्यो महासुरः ईदे चामरच्छान्यैः चतुरङ्गबलान्वितः अतानामैतैः षड्भिः उदग्राख्यो महासुरः ऐदितायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नीतैः अखिलो महासुरः अहितानां शतैः षड्भिः भास्कलो ईदेरणे गजवादिसहस्रौगैः अनेकैः परिवारितः कृतोरथानां कोट्या च युद्धे तस्मिन्नैध्यत विडालाख्योयुतानां च पञ्चाशद्भिरथायुतैः ईदे सन्निगे तत्र रथानां परिवारितः अन्ये शतात्तत्रायुतसो रथनाग अयेदिताः ईदुस्सन्निगे देव्या तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां गन्तीनां तथा हयानां सवितो युद्धे तत्र भूमैषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा ईदुसन्निगे देव्या खड्गैः परशुपट्टिशैः केचित् चिक्षुभुशक्तिः केचित् पाशांसतापरे देवीं खड्गप्रहारैस्तु तेषाम् अन्तं प्रचक्रमुः सापि देवी ततस्थानि शस्त्राण्यस्त्राणि चण्डिका नीले एव प्रशिक्षेत सहस्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेवेषु शस्त्राण्यस्त्राणि तेस्वरी सोऽपि क्रुद्धो दुतजडो दुतशटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषु बहुतासनव विश्वासान्मुचेयांश्च विद्यमानारणेऽम्बिका स एव सद्य सम्भूता गणा सहस्रसः किंदुस्ते परशुभिः बिन्दिपालासु पट्टिकैः नाशयन्तो सुरगणान् देवी शक्तिपबृंहिताः अवोदयन्दपटकान् गणासङ्कासत्सरे मृदङ्गाश्च गतैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गाभिश्च ततसो निजघ्नमहासुरान् पातयामास शैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचित् युधा तथा तीक्ष्णैः खड्गपातैः सतापरे
विपोष्टा निपातेन गदया भूषेरते वेमुष्य केचिद्रुधिरं मुसलेन वृषम् अताः केचिन् निपतिता भूमो भिन्ना शूलेन वचसि निरन्तरा सरोगेण कृता केचिद्रणाजिरे कल्याणकारिण प्राणान् मुमुक्षुदसार्दनाः तेषां चिद्भागवच्छिन्नाः छिन्नग्रीव तथा परे चिरां चिपेतुरन्येषाम् अन्ये मध्ये उदारिताः विच्छिन्नजङ्गा सपरे हेतुरुद्या महासुराः एकभागवच्छिच्चरणाः केचिद्देव्यादिदासताः छिन्ने चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायु दुर्देव्याः गृहीतं परमायुधाः नन्नचिच्छाप्रे तत्र युद्धे तूर्यलयासिताः कबन्धा छिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितेरतनागास्वै असुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्र भूत्समहारणः सोनितौगा महानैद्यः सद्यत्र पशुश्रूः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महान् सैन्यम् असुराणां तथाम्बिका निन्ये क्षयं यथा वह्नि तुलदारुमहाक्षयं तथ सिंहो महानादम् उत्सृजन् विकटेसरः शरीरेभ्यो मरारीणाम् असूय विचिन्दति देव्या गणैश्च तत्र कृतं युद्धं महासुरैः एतेषां ऋतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ओम जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः सर्वं जगदम्बार्पणमस्तु।